ನಮಸ್ಕಾರ ವೆಲ್ಕಮ್ ಬ್ಯಾಕ್ ಟು ಮೈ ಚಾನೆಲ್ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಕೃತಿಕಾ ನಕ್ಷತ್ರದವರು ವಿಷ್ಣು ಸಹಸ್ರನಾಮದ ಯಾವ ಶ್ಲೋಕಗಳನ್ನು ಹೇಳಿಕೊಳ್ಳಬೇಕೆಂದು ತಿಳಿಸುತ್ತೇನೆ ಒಂದನೇ ಪಾದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ ಈಶ್ವರೋ ವಿಕ್ರಮಿ ಧನ್ವಿ ಮೇಧಾವಿ ವಿಕ್ರಮ ಕ್ರಮ ಅನುತ್ತಮೋ ದುರಾದರ್ಶ ಕೃತಜ್ಞ ಕೃತಿರಾತ್ಮವಾನ್ ಈಶ್ವರೋ ವಿಕ್ರಮಿ ಧನ್ವಿ ಮೇಧಾವಿ ವಿಕ್ರಮ ಕ್ರಮ अनुत्तमो दुरादर्श कृतज्ञ कृतरात्ममान ईश्वरो विक्रमी धन्वी बेधावी विक्रमक्रमः. अनुत्तमो दुरादर्श कृतज्ञ कृतरात्ममान ईश्वरो विक्रमी धन्वी बेधावी विक्रमक्रमः. अनुत्तमो दुरादर्श कृतज्ञ कृतरात्ममान ईश्वरो विक्रमी धन्वी

ईशवः विक्रमी धन्वी बेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतरात्ममान ईशवः विक्रमी धन्वी बेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतरात्ममान ईशवः विक्रमी धन्वी बेधावी विक्रमक्रमः अनुत्तमो दुरादर्श ಈಶ್ವರೋ ವಿಕ್ರಮೀ ಅನುತ್ತಮೋ ದುರಾದರ್ಶ ಕೃತಜ್ಞ ದುರಾತ್ಮ ಎರಡನೇ ಪಾದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ ಸುರೇಶ ಶರಣಂ ವಿಶ್ವರೇತಾ ಪ್ರಜಾಭವಃ ಅಹ ಸಂವತ್ಸರೋ ವ್ಯಾ सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवच्छरो व्यालः प्रत्यय सर्वदर्शनः सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवच्छरो व्यालः प्रत्यय सर्वदर्शनः सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवच्छरो व्यालः प्रत्यय सर्वदर्शनः सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवच्छरो व्यालः प्रत्यय सर्वदर्शनः सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवच्छरो व्यालः प्रत्यय सर्वदर्शनः सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवच्छरो व्यालः प्रत्यय सर्वदर्शनः सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवच्छरो व्यालः प्रत्यय सर्वदर्शनः सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवच्छरो व्यालः

अजः सर्वेश्वरः सिद्ध सिद्धिसर्वादिरच्युतः नृषा कपिरमेयात्मा सर्वयोगमिनिश्रुतः अजः सर्वेश्वरः सिद्ध सिद्धिसर्वादिरच्युतः नृषा कपिरमेयात्मा सर्वयोगमिनि श्रुतः अजः सर्वेश्वरः सिद्ध सिद्धिसर्वादिरच्युतः नृषा कपिरमेयात्मा सर्वयोगमिनि अजः सर्वेश्वरः सिद्ध सिद्धिसर्वादिरक्षितः नृषा कपिरमेयात्मा सर्वयोगमिनि श्रुतः अजः सर्वेश्वरः सिद्ध सिद्धि सर्वादिरक्षितः नृषा कपिरमेयात्मा सर्वयोगमिनि श्रुतः अजः सर्वेश्वरः सिद्ध सिद्धिसर्वादिरक्षितः नृषा कपिरमेयात्मा सर्वयोगमिनि श्रुतः अजः सर्वेश्वरः सिद्ध सिद्धिसर्वादिरक्षुतः नृषा कपिरमेयात्मा सर्वयोगमिनिसृतः अजः सर्वेश्वरः सिद्ध सिद्धिसर्वादिरक्षुतः नृषा कपिरमेयात्मा सर्वयोगमिनिस्मृतः अजः सर्वेश्वरः सिद्ध सिद्धिसर्वादिरक्ष्युतः नृषा कपिरमेयात्मा सर्वयोगमिनि अजः सर्वेश्वरः सिद्धिरच्युतः अजः सर्वेश्वरः सिद्धि सर्वादिरच्युतः ऋषा कपिरमेत्मा सर्वयोग विनिस्मृतः नाल्के पादव श्लोक वसुर् वसुमन सत्य समात्मा संमितः समः अमोघ कृतिः वसुर्वसुमनासत्य समात्मासम्मितः अमोघ पुण्डरीकाक्षो वृषकर्मावृषाकृतिः वसुर्वसुमनासत्य समात्मासम्मितः अमोघ पुण्डरीकाक्षो वृषकर्मावृषाकृतिः वसुर्वसुमनासत्य समात्मासम्मितः अमोघ पुण्डरीकाक्षो ऋषकर्मावृषाकृतिः वसुर्वसुमनासत्य समात्मासम्मितः समः अमोघ पुण्डरीकाक्षो वृषकर्मावृषाकृतिः वसुर्वसुमनासत्य समात्मासम्मितः अमोघ पुण्डरीकाक्षो वृषकर्मावृषाकृतिः वसुर्वसुमनासत्य समात्मासम्मितः समः अमोघ पुण्डरीकाक्षो वृषकर्मावृषाकृतिः वसुर्वसुमनासत्य समात्मासम्मितः अमोघ पुण्डरीकाक्षो वृषकर्मावृषाकृतिः वसुर्वसुमनासत्य समात्मासम्मितः अमोघ पुण्डरीकाक्षो वृषकर्मावृषाकृतिः वसुर्वसुमनासत्य समात्मासम्मितः समः ಅಮೋಘ ಪುಂಡರೀಕಾಕ್ಷೋ ಋಷ ಕರ್ಮ ವೃಷಾ ಸತ್ಯ ಸಮಾತ್ಮ ಸಂಮಿತ ಸಮ ಅಮೋಘ ಪುಂಡರೀಕಾಕ್ಷೋ ಋಷ ಕರ್ಮ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಕೃತಿಕಾ ನಕ್ಷತ್ರದವರು ಯಾವ ಶ್ಲೋಕಗಳನ್ನು ಹೇಳಿಕೊಳ್ಳಬೇಕೆಂದು ತಿಳಿಸಿದ್ದೇನೆ ಈ ವಿಡಿಯೋ ನಮಗೆ ಇಷ್ಟವಾಗಿದ್ದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಕಮೆಂಟ್ ಹಾಗೂ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡುವುದನ್ನು ಮರೆಯಬೇಡಿ ಧನ್ಯವಾದಗಳು